ओम नमो भगवते वासुदेवाय। ओम श्री कृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं चतुर्थं दशकम्। अष्टाङ्गयोगवर्णनं योगसिद्धिवर्णनं च। कल्यतां मम कुरुष्व तावतीं कल्यते भवदुपासनय्यया स्पष्टमष्टविधयोगचर्यया तुष्टयाशु तव तुष्टिमाप्नुयाम्। ब्रह्मचर्य दृढतादिभिर्यमैराप्लवादिनियमैश्च पाविताः कुर्महे दृढममि सुखासनं पङ्कजाद्यमपि वा पङ्कजाद्यमपि वा भवत्पराः तारमन्तरनुचिन्त्य सन्ततं प्राणवायुमभियम्य निर्मलाः इन्द्रियाणि विषयादतापकृत्या स्मगे भवतु पासनोन्मुखाः अस्फुटेव भूषिते प्रयत्नतः धारये मद्दिशनां मुहुर्मुहुः तेन भक्तिरसमन्तराद्रताम् उद्वहेम भवदङ्घ्रिचिन्तकाः विस्फुटावयवभेदसुन्दरं त्वत्वपुः सुचिरशीलनावशात् आश्रमं मनसि चिन्तयामहे ध्यानयोगनिरतास्त्वदाश्रयाः ध्यायतां सकलमूर्तिमीदृशीम् उन्मिषन्मधुरताकृतात्मनाम् सान्द्रमोदरसरूपमान्तरम् ब्रह्मरूपमयि तेव भासते तत्समास्वदनरूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायक आश्रिताः पुनरतः परिच्युतौ आरभेमहि च धारणाधिकम् इत्थमभ्यसन त्वत्परात्मसुखकल्पितोत्सवाः मुक्तभक्तकुलमौलिताङ्गताः सञ्चरेम शुकनारदादिवत् त्वत्समाधिविजयेतु यः पुनर्मङ्क्षुमोक्षरति कक्रमेण वा योगवश्यमनिलं षडाश्रयैरुन्नयत्यज सुषुम्नया शनैः लिङ्गदेहमपि सन्त्यजन्नतः लीयते त्वयि परे निराग्रहः ऊर्ध्वलोकपुदुकीतुमूर्धतः सार्धमेव करणैर्निरीयते अग्निवासरवलक्षपक्षगैरुत्तरायणजुषा च दैवतैः प्रापितो रविपदं भवत्परः मोदवान् ध्रुवपदान्तमीयते आस्थितोत्तमः रालयेत् यदा शेषवक्त्रदहनोष्मणाद्यते ईयते भवदुपाशयस्तदा वेदः पदमतः पुरैव वा तत्र वा तव पदे तव वसन् प्राकृतः प्रलययेति मुक्तताम् स्वेच्छया खलु पुरा विमुच्यते संविभिद्य जगदण्डमोजसा तस्य चक्षितिपयो महोनिलत् व्योमकत् प्रकृति सप्तकावृतिः तत्तदात्मकतया विशन् सुखी याति ते पदमनावृतौ विभो अच्छिरादिगतिमीदृशी व्रजन् विच्युतिं न भजते जगत्पते सच्चिदात्मक भवद्गुणोदयान् चरन्तमनिलेश पाहि माम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ पंचमं दशकं विराट पुरुषोत्पत्ति वर्णनम् व्यक्ताव्यक्तमिदन्न किञ्चिदभवत् प्राक् प्राकृतः प्रक्षये मायायां गुणसाम्यरुद्ध विकृतौ त्वय्यागतायालयम् नो मृत्युश्च तदामृतं च समभून्नान्वो न रात्रिस्थितिः तत्रैकत्वमशिष्यतः किल परानन्दप्रकाशात्मना
कालकर्म गुणाच्च जीवनिवहा विश्वञ्च कार्यं विभो चिल्लीलारतिमेयुषि त्वयि तदा निर्लीन तामाययुः तेषान्नैव वदन्त्य सत्त्वमयि भोः शक्त्यात्मना तिष्ठताम् नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत् सम्भवः एवं तद्विपराद्धकालविगता वीक्षांसि सृक्षात्मिकां बिभ्राणे त्वयि चुक्षुभे त्रिभुवने भावाय माया स्वयं माया तत्खलु कालशक्तिरखिला दृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विगतस्तस्या सह यक्रियाम् माया सन्निहितो प्रविष्ट वपुषा साक्षीति गीतो भवान् भेदैस्तां प्रतिबिम्बतो विमिषिवान् जीवोऽपि नैवापरः कालादिप्रतिबोधितार्थ भवता सञ्चोदिता च स्वयं माया सा खलु बुद्धितत्त्वमसृजत्योऽसौ महानुच्यते तत्रासौ त्रिगुणात्मकोऽपि कोऽपि च महान् सत्त्वप्रधानस्वयं जीवेऽस्मिन् खलु निर्विकल्पमहमित्युद्बोध निष्पादकः चक्रेऽस्मिन् सविकल्पबोधकमहन् तत्त्वं मोहन् तत्त्वं महान् कल्पसौ सम्पुष्टं त्रिगुणैस्तमोति बहुलं विष्णो भवत्प्रेरणात् सोऽहं च त्रिगुणक्रमात् त्रिविधतामासाद्य वैकारिकः भूयस्तैजसतामसा विदिभवन्नाद्येन तत्त्वात्मना देवानिन्द्रियमानिनो कृतदिशा वातार्कभाष्यश्विनः मन्हीन्द्राच्युतमित्रकान् विदुविधि श्रीरुद्रशारीरकान् भूमन्मानसबुद्ध्यहङ्कृतिमिलच्चित्ताख्यवृत्त्यन्वितं तच्चान्तःकरण विभो तव बलात् तत्त्वांश एवासृजत् जातस्तैजसतो दशेन्द्रियगणस्तत्तामसांशात् पुनः तन्मात्रन्नपसो मरुत्पुरपते शब्दोज नित्वद्बलात् शब्दात् व्योम ततः सर्जित विभो स्पर्शन् ततो मारुतं तस्मात् रूपमतो महोर्तचरसं तोयं च गन्धं मही एवं माधव पूर्वकलनादाद्याद्य धर्मान्वितं भूतग्राममिमं त्वमेव भगवन् प्राकाशयत्तामसात् एते भूतगणास्तथेन्द्रियगणा देवाश्च जाता पृथक् नोषे कुर्भुवनाण्डनिर्मितविधौ देवैरमीभिस्तदा वर्णानाविधसूक्तिभिर्नुतगुणस्तत्त्वान्यमून्याविशन् चेष्टा शक्तिमुदीर्य तानि घटयन् हैरण्यमण्डव्यदाग अण्डन् तत्खलु पूर्वसृष्टसलिले तिष्ठत्सहस्रं समाग निर्भिन्दन्न कृताच्च दुर्दश जगद्रूपौ विराडाह्वयम् साहस्रैखरपादमूर्धनिवहै निःशेष जीवात्मकः निर्भातोऽसि मरुत्पुरातिपसमां त्रायस्स सर्वामयात् नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते अथ षष्ठं दशकं विराट् देहस्य जगदात्मत्ववर्णनम् एवं चतुर्दश जगन्मयताङ्गतस्य पातालमीश तव पादतलौ वदन्ति पादोर्ध्वदेशमपि देवरसातलन्ते पुल्भस्वयं खलु महातलमद्भुतात्मन्
जङ्घे तलातलमथो सुतलं च जानु किञ्चोरुभागयुगलौ वितलातले द्वे शोणीतलं जगनमम्बरमङ्गनाभिः पक्षश्च शक्रनिलयस्तव चक्रपाणि ग्रीवामहस्तव मुखं च जनस्तपस्तु फालं शिरस्तव समस्तमयस्य सत्यम् एवं जगन्मयतनो जगदाश्रितैरप्यन्यैर्निबद्धवपुषे भगवन्नमस्ते त्वद्ब्रह्मरन्ध्र पदमीश्वर विश्वकन्द छन्दांसि केशव गणास्तव केशपाशाः उल्लासि चिल्लियुगलं दृगिनस्य गेहम् पक्ष्मानि रात्रिदिवसौ सविता च नेत्रे निःशेष विश्वरचनाच्च कटाक्षमोक्षः कर्णौ दिशोष्वियुगलं तव नासिके द्वे लोभत्रपे च भगवन्नतरोत्तरोष्टौ तारागणाश्च दशनाश्च दंष्ट्र माया विलासहसितं स्वसितं समीरः जिह्वा जलौ वचनमीश शकुन्तपङ्क्तिः सिद्धादय स्वरगणा मुकरन्ध्रमग्निः देवाभुजास्तनयुगं तव धर्मदेवः पृष्ठन् त्वधर्मैतदेव मनःशुद्धांशुः अव्यक्तमेव हृदयाम्बुजमम्बुजाक्ष कुक्षिः समुद्रनिवहा वसनन्तु सन्ध्ये क्षेत्रः प्रजापतिरसौ वृषणौ च मित्रः श्रोणीस्थलं मृगगणः पदयोर्नकास्ते अस्त्युष्टसैन्धवमुखागमनन्तु कालः विप्रादिवर्णभवनौ पद पद पदनाब्ज बाहुचारुर्युग्मचरणं करुणाम्बुदे ते संसारचक्रमयि चक्रधर क्रियास्ते वीर्यं महासुरगणोत्थिकुलानि शैलाः नाड्यस्तरिसमुदयस्तरवच्चरोमजीयादिदौ वपुरनिर्वचनीयमीश ईदृग्जगन्मयवपुस्तव कर्मभाजां कर्मावसानसमये स्मरणीयमाहुः तस्यान्तरात्मवपुषे विमलात्मने ते पातालयाधिपनमोऽस्ति निरुन्धिरोगान् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ सप्तमं दशकं वैकुण्ठदर्शनं च हिरण्यगर्भोत्पत्तिवर्णनम् एवं देव चतुर्दशात्मक जगद्रूपेण जातः पुनः तस्योर्ध्वं खलु सत्यलोकनिलये जातो सिद्धार्था स्वयं यं शंसन्ति हिरण्यगर्भमखिल त्रैलोक्य जीवात्मकं यो भूत्स्फीतरजो विकार विकसन्नाना तिसृक्षारसः सोऽयं विश्वविसर्गदत्त हृदय सम्पश्यमान स्वयं बोधं कल्वनवाप्य विश्वविषयं चिन्ताकुलस्तस्तिवान् तावत्त्वं जगतां पते तपतपेत्येवं हि वैकायसी पाणिमेनमशिश्रवक्षुतिसुखां पूर्वं तपः प्रेरणाम् कोऽसौ मामवदत्पुमानिति जला पूर्णे जगन्मण्डले दिक्षोद्वीक्ष्य किमप्यनीक्षितवता वाक्यार्थमुत्पश्यता दिव्यौ वर्षसहस्रमाततपसा तेन त्वमाराधितः तस्मै दर्शितवानसि स्वनिलयौ वैकुण्ठमेकाद्भुतम् माया यत्र कदापि नो विकुरुते भाते जगद्भ्यो बहिः शोकक्रोधविमोहसाध्वसमुखा भावास्तु दूरङ्गताः सान्द्रानन्दझरी च यत्र परमज्योतिप्रकाशात्मके
तत्ते धाम विभावितौ विजयते वैकुण्ठरूपं विभो यस्मिन्नाम चतुर्भुजा हरिमणिश्यामावतात्तद्विषग नानाभूषणरत्नदीपितदिशो राजद्विमानालयाः प्राप्त तथा विद्धोन्नतपदा दीव्यन्ति दिव्या जनाः तत्ते धाम निरस्त सर्वशमलौ वैकुण्ठरूपं जयेत् नाना दिव्यवधूजनैरपि वृता विद्युल्लता तुल्यया विश्वोन्मादन हृद्यगात्रलतया विद्योतिता शान्तरा त्वत्पादाम्बुज सौरभैककुतुकाल्लक्ष्मी स्वयं लक्ष्यते यस्मिन् विस्मयनीय दिव्य विभवन् तत्ते पदं देहि मे तत्रैवं प्रतिदर्शिते निजपते रत्नासनाध्यासितं भास्वत्कोटिलसत्किरीटकटकाद्या कल्पति प्राकृति श्रीवत्साङ्कितमात्तकौस्तुभमणिच्छायारुणं कारणं विश्वेशान्तवरूपमैक्षतविधिस्तत्ते विभो पातु मे कालाम्भोदकलाय कोमलरुचि चक्रेण चक्रन् दिशाम् आवृण्वानमुदारमन्दहसितस्यन्तः प्रसन्नाननम् राजकम्बुगधारि पङ्कजधर श्रीमद्भुजामण्डलम् स्रष्टुस्तुष्टिकरवपुस्तव विभो अद्रोगमुद्वासयेत् दृष्ट्वा सम्भृत सम्भ्रम कमलभूत्वत्पाद पातोरुहे हर्षावेशवशौ वदो निपतितः प्रीत्या कृतार्थी भवन् जानास्येव मनीषितं मम विभो ज्ञानं तथा पादय द्वैताद्वैत भवत्स्वरूप परमित्याचष्ट तन्त्वं भजे आताम्रे चरणे विनम्रमततं हस्तेन हस्ते स्पृशन् बोधस्ते भविता न सर्ग विधिर्बन्धोऽपि सञ्जायते विद्याभाष्यगिरं प्रतोष नितरान् तच्चित्तगूढस्वयं सृष्टौ तं समुदैरयस्य भगवन्नुल्लासयोल्लागताम् नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते